दे दो मन। पहिली वाले हाथ में एक तो बड़ा देवा। बाबा। और पतली 400। अभी बंद करा दिया। लागे लागे। हरि ओम महापवित्र पवित्र मंदिर का पवित्रम पुनादि पवित्रम प्रतिष्ठा। तीनों पान के 12 पिंडा की स्नान करा। दूसरा से हरि ओम गंगायम नमः सरस्वती स्नानं समर्पयामि। स्नानं प्रतिष्ठा। चंदन लागे बंदरे लगा के, ठीक है? चंदन हम अब कहाँ है? मंगा। ये वाली उंगली से तीनों पान में 12 पिंडा लगना चाहिए। हरि ओम श्री चंदन खंडन दीपम चंदनम प्रतिष्ठा। ते जल लो मडा थोड़ा जल लावे हो। जा पाणी लाव मग। निकाले भेजा। पूजयामि पूजयामि पिंड देवी देवताभ्यो नमः। का कहा था? ऊपर से उठे देती आप। तो जुड़न सामान निकाल लीजिए बर्तन भरवा जी लाए हैं। बिल बता। चल पे क्या सब महाराज के ना एक ना वो चीज ला के देन ता। ना ते लोग बोलू के बांधा ने बता मन के कोई इसलिए रखे भगवा रंग वाले ला दो। ले आना। नहीं तो महाराज थोड़ा दाल भात सब्जी सांगे बता देंगे को रखते हैं। यस्मै मात्रेण जन्मब्रह्म यस्तस्मै नमस्तस्मै विष्णुवे विष्णुवे नमस्तस्मै भूतानि भूतेभ्यो। चलिए आप लोग प्रारंभ कीजिए। अनेक रूप रूपाणि विष्णुवे विष्णुवे सत्यं सत्वादं दर्शने पवने च सर्वो यच्च सन्तु ब्रह्म कुन्ति भवत किमेकं देवतं लोके किं वैकं भवः यस्तो खलु कञ्चन्त पन्तीय संसुर को धर्मसंग धर्माण भवतो कर्मवः किं जगं मुच्यते जन्तु च संसारः। श्रीविष्णुवाच जगत्प्रभु देवं भवन्ति सत्त्वेन भवतो सत्त्वेन तमेवाशं नित्यं भक्तो पुरुषं ध्यानवस्तु नन्दस्य जनाते ध्यानादेन्द्रं विष्णु सर्वलोकमहेश्वरं भोगान्तं मुन्तो सगङ्गामे भ्रमणं तं धर्मज्ञं लोकानोऽपि लोकलोको भवदूतं सर्वतो बुद्धं एषे सर्वधर्माणां भवतो धर्मः युक्ते पुण्येश गुन्ते सदा परमेव महीतेज परमो मत्वा परमेव महत्त्वं ब्राह्मणे नमः स्वाहा। ओम सोमाय नमः स्वाहा। ओम किसानाय नमः स्वाहा। ओम इंद्राय नमः स्वाहा। ओम अग्ने नमः स्वाहा। ओम देवाय नमः स्वाहा। ओम नित्याय नमः स्वाहा। ओम धर्माय नमः स्वाहा। ओम देवे नमः स्वाहा। ओम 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 विष्णुदेभ्यो नमः स्वाहा। ओम नमः स्वाहा। ओम भूतनागेभ्यो नमः स्वाहा। ओम इंद्राभ्यो नमः स्वाहा। ओम सिद्धाय नमः स्वाहा। ओम नंदिने नमः स्वाहा। ओम सूर्यमानभ्यो नमः स्वाहा। ओम ज्योतिषभ्यो नमः स्वाहा। ओम दुर्गाय नमः स्वाहा। ओम विष्णुवे नमः स्वाहा। ओम सुधाय नमः स्वाहा। ओम स्वाहा। नमः स्वाहा। नमः स्वाहा। आप सामने डाला ना सामने। मोठं ध्यान म्हणतो तुम्हाला पण होती हवन करा. मोठा नावा पण होती ध्यान. आप साकला डालो चलिए आप साकला डालेंगे। हाँ कीर्ति है ये साकला डालेंगे। चलिए ओम मद्भ्यो नमः स्वाहा स्वाहा ओम नमः स्वाहा स्वाहा ओम पृथ्वी नमः स्वाहा स्वाहा गणेभ्यो नमः स्वाहा स्वाहा गणेभ्यो नमः स्वाहा स्वाहा देवी नमः स्वाहा स्वाहा ओम नमः स्वाहा स्वाहा शिवाय नमः स्वाहा स्वाहा रुद्राय नमः स्वाहा स्वाहा शक्तये नमः स्वाहा स्वाहा रुद्राय नमः स्वाहा स्वाहा शिवाय नमः स्वाहा स्वाहा शिवाय नमः स्वाहा स्वाहा शिवाय नमः स्वाहा भगवान नमः स्वाहा स्वाहा जय नमः स्वाहा स्वाहा ओम विश्वामित्राय नमः स्वाहा स्वाहा ओम विष्णवे नमः स्वाहा स्वाहा ओम दुर्गन्धे नमः स्वाहा स्वाहा ओम शक्तये नमः स्वाहा स्वाहा ओम श्री नमः स्वाहा स्वाहा ओम दन्ते नमः स्वाहा स्वाहा ओम इंद्रे नमः जाऊ दे खाली. स्वाहा स्वाहा ओम ब्रह्माय नमः स्वाहा स्वाहा ओम सर्वे नमः स्वाहा स्वाहा ओम सर्वे नमः स्वाहा स्वाहा ओम सूर्याय नमः स्वाहा स्वाहा ओम शिवाय नमः स्वाहा स्वाहा ओम कृष्णाय नमः स्वाहा स्वाहा ओम विनिताय नमः स्वाहा। स्वाहा। चलिए एक बार भोजन कर दे अग्नि देव। होत्रादोहि स्वाहा नाभ्यानिरन्तरिचमं शिष्णो यमदापद्यां वेदिता सोत्रा तथा लोकान् लागल्यन्ना स्वाहा। ॐ छन्दा ॐ तस्माद्धायते जोव्यते आनन्दन्ते आजुमाज्वा स्वाहा। ॐ तं यज्ञं मनसि प्रोच्यं पुरुषात्मना तेन देवाङ्गं साकारयन्ना स्वाहा। ॐ ततो पुरा स्वाहा। ॐ जगेन यज्ञमय छन्ददेवस्थानि धर्माणि प्रथमान्यासन्नते हनागं महिमानः सचन्द्रि यत्र पूर्वी साध्या सन्ति देवाः स्वाहा। पांच पांच आहुति गुरु महाराज के नाम से। कुछ नैवेद्य मीठा हुआ है तो तोड़ के लाना। तोरण की भी पूजा करनी है। तोरण तोरण तथा लोकान् ब्रह्मा जी के पास भी नैवेद्य करो। दोनों ओम सर्वग्रागण्यघातानि दधिशयुतानि च समानं वज्रोज्यान्ति निमित्तं प्रतिग्रेतावः निमित्तं निवेदयामि। आप ही रखना ब्रह्मा जी के पास। तोरण की पूजा करना। तोरण के त्र्यंबकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वरुक्मिबन्धनान् मृत्योर्मुक्षीमामितात्। सिन्दूर लगाते हैं। ओम चित्रं सर्वप्रथम सौभाग्यं सुवर्णं सुन्दरं चैव सुन्दरं प्रतिगृहीतामः सुन्दरं समर्पयामि। अविनाश माल्यादीनि सुगन्धैः माल्यादीनि पुष्पाणि पुष्पाणि समर्पयामि। चलिए अब जो है थोड़ा सुबह की पूजा करेंगे। घी जगह डालेंगे ना, थोड़ा स्नान करा के स्नान करो। आगे तापे पर मत बैठे रहो, पीछे घूम जाओ थोड़ा सा। ठंडा लगा थोड़ा सा जल डालो भाई ऊपर। सिंदूर करिए।